എല്ലാ അമൃതാത്മാക്കൾക്കും നമസ്കാരം ശ്രീമദ് ഭഗവത്ഗീത രണ്ടാമധ്യായമായ സാഖ്യ യോഗത്തിലെ ഏഴ് എട്ട് ഒൻപത് ശ്ലോകങ്ങളാണ് ഇന്ന് നമ്മൾ പഠിക്കുന്നത് ഏഴാമത്തെ ശ്ലോകം നോക്കാം ഓ श्रीगुरुभ्यो नमः ॐ श्रीपरमात्मने नमः ललिताम्बिकायै नमः श्री ललिताम्बिकायै नमः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्म सम्मूढचेताः पृच्छामि त्वा धर्म सम्मूढचेता येयस्यान्निश्चितम् ब्रूहि ये शिष्यस्तेऽहम् शाधि माम् त्वाम् प्रपन्नम् शिष्यस्तेऽहम् शाधि माम् त्वाम् प्रपन्नम् कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वाम् धर्म स्वभाव पृच्छामि त्वा धर्म सम्मूढचेता यच्छ्रेयस्यान्निश्चितम् ब्रूहितन्मे शाधि मां प्रपन्नम् यच्छ्रे पूर्णमाय श्लोकम् कार्पण्यदोषोपहतः स्वभावः प्रच्छामि त्वाम् धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितम् ब्रूहि तन्मे शिष्यस्तेऽहम् शाधि मां त्वां प्रपन्नम् कार्पण्यदोषो बृहतः स्वभावः पृच्छामि എട്ടാമത്തെ ശ്ലോകം നശ്യാമി മമാ യക്ഷോകുച്ഛോഷണമിന്ദ്രി യോകമുച്ഛോഷണ अवाप्य भूमाव स पद्म वृद्धम् अवाप्य भूमाव सुराणामपि चाधिपत्यम् राज्यं सुराणामपि चाधिपत्य न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपद्मृद्धम् राज्यम् सुराणामपि चाधिपत्यम् अवाद्य भूमा वसपत्नवृद्धम् राज्यम् सुराणामपि चाधिपत्यम् पूर्णमाय श्लोकम् न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपद्मृद्धम् राज्यं सुराणामपि चाधिपत्यम् न हि प्रपश्यामि ममाद्यात् यच्छोकमुच्छोषणमिन्द्रिया न्वदाम ते श्लोकम् सञ्जय उवाच संशय उवाच एवमुक्त्वा हृषि केश एव हृषि गुडाकेशः परन्तपः गुडा नयोत्स्य इति गोविन्दम् नयोत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूव उक्त्वा तूष्णी बभूव सञ्जय उवाच एवमुक्त्वा केशम् गुडाकेशः परन्तपः सञ्चय उवाच एवमुक्त्वा ऋषि केशम् गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूव उक्त्वा तूष्णी बभूव पूर्णमाय श्लोकम् सञ्जय उवाच एवमुक्त्वा हृषि केशम् गुडाकेशः परम तपः नयत् स्या इति गोविन्दम् उक्तवातोष्णीं बहुवः संजय उवाच एवमुत्त्वा कृषिकेशं गुडाकेश परन्तपः नय <laughs> ो नमः गुरुभ्यो नमः हरिः ॐ